देवीं च संस्त्वा लभे पुत्रं प्रियाव्रतः यशस्वीनं च राजेन्द्रं षष्ठी देवी प्रसादतः। षष्ठी स्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं सुचिरजीवनं। वर्षमेकं च या भक्ता संस्तुत्येदं शृणोति च सर्वपापविनिर्मुक्ता महाबन्धा प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्दं यशस्विनं सा चिरायुष्मन्तमेव षष्ठीदेवी प्रसादतः। काकबन्धा च या नारी मृतपत्या च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति।